सोमः पुनानो अर्षति सहस्रधारो अत्यभिः वाजोरिन्द्रस्य निष्कृतम् पवमानमवस्य वो विप्रमभिप्रगायत सुष्वाणम् देववीतजे पवन् देवाजसातजे सोमाः सहस्रपाजसः गृणाना देववीतजे उत नो वाजसातजे पवस्व बृहतीरिषाः द्युमदिन्दो सुवीर्यम् तेन सहस्रिणम् रगिम् पवन्तामासु वीर्यम् सुवाना देवास इन्दवः अत्याहिजानान हेतृभिरसृग्रम् वाजसातजे विवारमव्यमाशवाः वाश्रा अर्षन्तीन्दवोऽभिवत्सन्नधेनवाः दधन्विरेगभस्त्योः जुष्ट इन्द्राजमत्सरः पवमानकनिक्रदते विश्वा अपद्विषो ओजहि अपघ्नन्तो अरावणः पवमानाः स्वर्दृशाः योनावृतस्य सीदत परिप्रासिष्यदत्कविः सिन्धोरूर्मावधिश्रितः कारम् बिभ्रत्पुरुस्पृहम् गिरायति सपन्धवः पञ्चव्राता अपस्यवाः परिष्कृण्वन्ति धर्णसिम् आदस्य शुष्मिणो रसे विश्वे देवा अमत्सत यदि गोभिर्वसाजते निरिणानो विधावति जहच्छर्याणि तान् वा अत्रासञ्जिघ्नते जुचा नप्तिभिर्यो विवस्वतः शुभ्रो नमामृजेजुवा गाः कृण्वानो न निर्निजम् अतिश्रितीतिरश्चता गव्याजिगात्यन्या वग्नुमियर्तियं विदे अभिक्षिपः समग्मतमर्जयन्तीरिषस्पतिम् पृष्ठागृभ्रतवाजिनाः परिदिव्यानि मर्मृषद्विश्वानि सोमपार्थिव वसूनि जाह्यस्मजुः एष धिजाजात्यन्व्याशूरो रथेभिराशुभिः गच्छन्निन्द्रस्य निष्कृतम् एष पुरोधिजायते बृहते देवता तजे यत्रामृता स आसते एष हितो विनीयतेऽन्तः शुभ्रावतापथा यदि तुञ्जन्ति भूर्णजः एष शृङ्गाणि दोधुवच्छिषीतेजोथ्यो वृषा नृम्णा दधान ओजसा एष रुक्मिभिरीगते बाजी शुभ्रेभिरंशुभिः पतिः सिन्धूनाम् भवन्ने एष वसूनि पिब्दना परुषा जरिवाम् अति अवशादेषु गच्छति एतम् मृजन्ति मर्ज्यमुपद्रोणेष्वाजवाः प्रचक्राणम् महीर्षाः एतमुत्यन्दशक्षिपो मृजन्ति सप्तधीतजाः स्वायुधम् वदिन्दमम् प्रते सोतार ओण्यो ओरसंवदा जघृष्वजे सर्गो न तक्त्येतशः क्रत्वा दक्षस्य रथ्यमपोवसानमन्धसा गोषामण्वेषु सश्चिमा अनप्तमप्सु दुष्टरम् सोमम् पवित्र आसृज
पुनीहीन्द्राजपातवे प्रपुनानस्य चेतसा सोमः पवित्रे अर्षति क्रत्वा सधस्थमासदत् प्रत्वा नमोभिरिन्दव इन्द्रसोमा अधृक्षत महेभराजकारिणाः पुनानो रूपे अव्यये विश्वा अर्षन्नभिसृजाः शूरो न गोषु तिष्ठति दिवो न सानुपिप्युषी धारा सुतस्य वेधसाः वृथा अपवित्रे अर्षति त्वं सोमविपश्चितन्तना पुनान आजुषु अव्यो वारं विधावसि प्रनिम्रेणे एव सिन्धवो घ्नन्तो वृत्राणि भूर्णजः सोमा अतृग्रमाशवाः अभिसुवानास इन्दवो वृष्टजः पृथिवीमिव इन्द्रम् सोमासो अक्षरन् अत्योर्मिर्मत्सरो मदः सोमः पवित्रे अर्षति विघ्नन् रक्षांसि देवजुः आकलशेषु धावति पवित्रे परिषिच्यते उक्थैर्यज्ञेषु वर्धते अतित्रीसो ओमरोचनारोहन्नभ्राजसे दिवम् इष्णन्सूर्यन्न चोदजः अभिविप्रा अनूशतमूर्धने यज्ञस्य कारवाः दधानाश्चक्षसि प्रियम् तमुत्वा वाजिनन्नरो ओधीभिर्विप्रा अभस्यवाः मृजन्ति देवता तजे मधोर्धारामनुक्षरतीव्रः सधस्थमासदः चारुर्ऋताय पीतजे परिसुवानो गिरिष्ठाः पवित्रे सोमो अक्षाः मदेषु सर्वधा असि त्वं विप्रस्त्वं कविर्मधुः प्रजातमन्धसः मदेषु सर्वधा असि तव विश्वे सजोषसो देवासः पीतिमाशत मदेषु सर्वधा असि आयो विश्वा निवार्या वसूनिहस्तजोर्दधे मदेषु सर्वधा असि य इमे रोदसी महीसं मातरे एव दोहते मदेषु सर्वधा असि परिजो रोदसी उभे सद्यो वाजेभिरर्षति मदेषु सर्वधा असि सशुष्मी कलशेष्वा पुनानो अचिक्रदत् मदेषु सर्वधा असि यत्सोमचित्रमुख्यम् दिव्यम् पार्थिवम् वसु तन्नः पुनान आभर युवम् हि स्थस्वर्पति इन्द्रश्च सोमगोपति ईशानापिप्यतन्धिजाः वृषा पुनान आयुषुस्तनयन्नधिबर्हिषि हरिः सन्योनिमासदत् अवावशन्तधीतजो वृषभस्याधिदेतसि सूनोर्वत्सस्य मातराः कुविद्वृषण्यन्तीभ्यः पुनानो गर्भमादधत् याः शुक्रम् दुहते पयाः उपशिक्षापतस्थुषो अभिजसमाधे एहि शत्रुषु पवमानविदारगिम् निशत्रो सोमवृष्ण्यन्निषुष्मन्निवयस्थिर दूरे वा असतो अन्तिव
प्रकविर्देववीतयेभ्यो वारेभिरर्षति साह्वान् विश्वा अभिस्पृधाः सहिष्मा आचरितृभ्य आवाजङ्गोमन्तमिन्वति पवमानः सहस्रिणम् परिविश्वा निचेतसा मृषसे पवसे मती स नः सोमश्रवो विदः अभ्यर्ष्य बृहद्यशो भगवद्भ्यो ध्रुवम् रगिम् इषम् स्तोतृभ्य आभर त्वम् राजे एव सुव्रतो गिरः सोमा विवेशिथ पुनानो वह्ने अद्भुता स वह्निरप्सु दुष्टरो मृज्यमानो गभस्त्योः स्तोमश्च मूषु सीदति क्रीळुर्मखो नमम् भजुः पवित्रम् सोम गच्छसि दधत्स्तोत्रे सुवीर्यम् एते धावन्तीन्दवः सोमा इन्द्रा आजघृष्वजः वत्सरासस्पर्विताः प्रवृण्वन्तो अभियुजः सुष्वजे वरिवो विदाः स्वयम् स्तोत्रे वजस्कृताः वृथा क्रीडन्त इन्दवः सधस्थमभ्येकमिते सिन्धोरोर्माव्यक्षरन् एते विश्वानि वार्या पवमानास आशत हितान सप्तजोरथे आस्मिन् पिशङ्गमिन्दवो दधातावेनमादिशे यो अस्मभ्यमराव ऋभुर्नरथ्यन्न बन्धधाताकेतमादिशे शुक्राः पवध्वमर्णसा एत उत्ये अवीवशन् काष्ठाम् वाजिनो अक्रता ततः प्रासा विशुर्मतिम् एते सोमा आस आशभोरथा इव प्रवाजिनाः सर्गा सृष्टा अहेषता एते वाता इवोरवः पर्जन्यस्येव वृष्टजाः अग्नेरिव भ्रमावृथा एते पूता विपश्चितः सोमा आसो दध्या आचिरः विपाव्या आनशुर्धिजाः एते मृष्टा अमर्त्याः ससृवांसो न शश्रमुः इयक्षन्तः पथोरजाः एते पृष्ठा निरोदसोर्विप्रयन्तो व्यानशुः उतेदमुत्तमम् रजाः तन्तुम् तन्वानमुत्तममनुप्रवत आचत उतेदमुत्तमाय्यम् त्वम् सोमपणिभ्य आवसुगव्या निधारजः ततन्तन्तुमचिक्रदः सोमा अथृग्रमाशभो मधोर्मदस्य धारज अभिविश्वानि काव्या अनुत्प्रत्नास आजवः पदन्नवीयो अक्रमुः रुचे जनन्त सूर्यम् आपवमाननो भरार्यो अदा आशुषो गयम् कृधि प्रजावतीरिषाः अभिसोमा आस आजवः पवन्ते मद्यम् मदम् अभिकोशम् मधुश्च्युतम् सोमो अर्षति धर्णसिर्दधान इन्द्रियम् रसम् सुवीरो अभिषस्तिपाः इन्द्राजसोमपवसे देवेभ्यः सधमाद्याः इन्दो वाजम् शिशाससि
अस्य पीत्वा मदानामिन्द्रो वृत्राण्यप्रति जघान जघनज्जनो प्रसोमासो अधन्विषुः पवमानास इन्दवः श्रीणाना अप्सुमृञ्जत अभिगावो अधन्विषुरापो न प्रपताजतीः पुनाना इन्द्रमाशत प्रपवमानधन्वसि सोमेन्द्राजपातवे नृभिर्यतो विनीयसे त्वम् सोमधृमादनः पवस्वचर्षणीसहे सस्निर्यो अनुमाद्याः इन्दो यदद्रिभिः सुतः पवित्रम् परिधावसि परमिन्द्रस्य धाम्ने पवस्ववृत्रहन्तमोक्थेभिरनुमाद्याः शुचिः पावको अद्भुतः शुचिः पावक उच्यते सोमः सुतस्य मध्वाः देवावीरघशंसः पवस्वदक्षसाधनो देवेभ्यः पीतरे हरे मरुद्भ्यो वाजवे मदाः पवमानधिजाहितो ओभिजो निङ्गनिक्रदते धर्मणा वाजुमाविश सन्देवैः शोभते वृषा कविर्यो नावधि प्रियः वृत्रः देव वीतमः विश्वारूपाण्या विशन् पुनानो जातिहर्यतः यत्रामृता स आसते अरुषो जनयन् गिरः सोमः पवत आजुषके इन्द्रम् गच्छन् कविक्रतुः आपवस्वमदिन्दमपवित्रम् धारजाकवे अर्कस्य योनिमासदम् तममृक्षन्तवाजिनमुपस्थे अदितेरधि विप्रासो अन्व्या अधिजा तङ्गावो अभ्यनूषत सहस्रधारमक्षितम् इन्दुम् धर्तारमादिपः तम् वेधाम् मेधजाह्यन्पवमानमधिद्यवि धर्णसिम्भूरिधाजसम् तमह्यन्भुरिजोऽर्धिजा संवसानौ विवस्वतः पत्यो वाचो अदाभ्यम् तम् सानावधिजामजो हरिम् हिन्वन्त्यद्रिभिः हर्यतम् भूरिचक्षसम् तन्त्वा हिन्वन्ति वेधसः पवमानगिरावृधम् इन्दविन्द्राजमत्सरम् एष कविरभिष्टुतः पवित्रे अधितोषते पुनानोघ्नन्नपस्रिधाः एष इन्द्राजवाजवे स्वर्जित्परिषिच्यते पवित्रे दक्षसाधनः एष नृभिर्विनीयते दिवो मूर्धा वृषा सुतः सोमो वनेषु विश्वविते एष गव्युरचिक्रदत्पवमानो हिरण्यजुः इन्दुः सत्राजितस्तृतः एष सूर्येण हासते पवमानो अधिद्यवि पवित्रे मत्सरो मदाः एष शुष्म्यशिष्यदन्तरिक्षे वृषा हरिः पुनान इन्दुरिन्द्रमा एष द्वाजीहितो नृभिर्विश्वविन्मनसस्पतिः अव्यो वारम् विधावति एष पवित्रे अक्षरत्सोमो देवेभ्यः सुतः विश्वाधामान्याविशन्
एष देवः शुभायते धियो नावमर्त्यः वृत्रः देव वीतमः एष वृषाकनिक्रदद्दशभिर्जामिभिर्यतः अभिद्रोणानि धावति एष सूर्यमरोचयत्पवमानो विचर्षणिः विश्वाधामानि विश्ववित् एष शुष्म्यदाभ्यः सोमः पुनानो अर्षति देवावीरघशंसः प्रास्य धारा अक्षरन् वृष्णः सुतस्यौजसा देवा अनुप्रभूषतः सप्तिम् मृजन्ति भेधसो गृणन्तः कारवो गिरा ज्योतिर्जज्ञानमुख्यम् सुषः सोमतानि ते पुनानाय प्रभूवसो वर्धा समुद्रमुख्यम् विश्वावसूनि सञ्जयन्पवस्वसो मधारजा इनुद्वेषांसि सध्र्यक् रक्षासु नो अररुषस्वनात्समस्य कस्यचित् निदो यत्र मुमुच्महे येन्दोपार्थिवम् रगिम् दिव्यम् पवस्वधारजा द्युमन्तम् शुष्ममाभर प्रधारा अस्य शुष्मिणो वृथा पवित्रे अक्षरन् पुनानो वाचमिष्यति इन्दुर्हि जानः सोतृभिर्मृज्यमानः कनिक्रदते इगर्ति वग्नुमिन्द्रियम् आनः शुष्मन् दृशाह्यौ वीरवन्तम् पुरुस्पृहम् पवस्वसो मधारजा प्रसोमो अतिधारजा पवमानो असिष्यदत् अभिद्रोणान्यासतम् अप्सुत्वा मधुमत्तमम् हरिम् हिन्वन्त्यद्रिभिः इन्दविन्द्राजपीतजे सुनोता मधुमत्तमम् सोममिन्द्राजवज्रिणे चारुम् शर्धाजमत्सरम् प्रसोमा आसस्वाध्या पवमानासो अक्रमुः रजिम् कृण्वन्ति चेतनम् दिवस्पृथिव्या अधिभवेन्दोद्युम्नवर्धनः भवावाचानाम् पतिः तुभ्यम् वाता अभिप्रियस्तुभ्यमर्षन्ति सिन्धवः सोमवर्धन्ति ते महाः आप्या आगस्वसमे एतु ते विश्वतः सोमवृष्ट्यम् भवावाजस्य सङ्गथे तुभ्यम् गावो घृतम् पजो बभ्रो दुदुह्रे अक्षितम् वर्षिष्ठे अधिसानवी स्वायुधस्य ते सतो भुवनस्य पते वजम् इन्दो सखित्वमुष्पसि प्रसोमा आसोमदच्युतः श्रवसेनो मघोनाः सुता विदथे अक्रमुः आदीन्द्रितस्य जोषणो हरिम् हिन्वन्त्यद्रिभिः इन्दुमिन्द्राजपीतजे आदीम् हंसो यथा गणौ विश्वस्यावीव शन्वतिम् अत्यो न गोभिरज्यते उभे सोमावचाकशन् मृगो न तक्तो अर्षसि सीदन्नृतस्य योनिमा अभिगावो अनूषतजोषा जारमिव प्रियम् अगन्नाजी यथा आहितम् अस्मेधे एहिद्युमद्यशो मघवद्भ्यश्च मह्यम् च
स निम्मेधामुतः श्रवाः प्रसोमा आसो विपश्चितोपान्नयन्त्यूर्मजाः वना आनि महिषा इव अभिद्रोणा आनि बभ्रवः शुक्रा ऋतस्य धारज वाजङ्गोमन्तमक्षरन् सुता इन्द्राय वाजवे वरुणाय मरुद्भ्याः सोमा अर्षन्ति विष्णवे तिस्रो वाच उदीरते गावो मिमन्ति धेनवाः हरिरेधिकनिक्रदते अभिब्रह्मीरनूजत जह्वीर्ऋतस्य मातराः मर्मृज्यन्ते दिवः शिशुम् राजः समुद्रांश्चतुरोऽस्मभ्यम् सोमविश्वताः आपवस्व सहस्रिणाः प्रसुवानो धारजातनेन्दुर्हिन्वानो अर्षति रुजदृढाव्योजस सुत इन्द्राय वाजवे वरुणाय मरुद्भ्याः सोमो अर्षति विष्णवे वृषाणम् वृषभिर्यतम् सुन्वन्ति सोममद्रिभिः दुहन्ति शक्मनापयाः भुवत्रितस्य मर्ज्यो भुवदिन्द्राय मत्सरः संरूपैरज्यते हरिः अभिवृतस्य विष्टपन् दुहते वृष्णिमातरः चारुप्रियतमम् हविः समे नमः हृता इमा गिरो अर्षन्ति सस्रुताः धेनोर्वाश्रो अवीवशते आनः पवस्वधारजा पवमानरगिम् पृथुम् यजा ज्योतिर्विदासिनः इन्दो समुद्रमीङ्खज पवस्व विश्वमेजज राजोधर्ता न ओजसा त्वजा वीरेण वीरवोभिष्यामभृतन्यतः क्षराणो अभिवार्यम् प्रवाजबिन्दुरिष्यति सिषा आसन्वाजसा ऋषिः व्रताविदान आयुधा तङ्गीर्भिर्वा आचमीङ्खयम् पुनानौ वा आसजामसि सोमञ्जनस्य गोपतिम् विश्वो यस्यौ व्रते जनो दाधारधर्मणस्पतेः पुनानस्य प्रभूवसोः असर्जिरथ्यो यथा पवित्रे चम्बोः सुतः कार्ष्मन् वाजीन्यक्रमीते स वह्निः सोमजागृभिः पवस्वदेववीरति अभिकोशम् मधुश्च्युतम् स नो ज्योतींषि पूर्व्यपवमानविरोचज क्रत्वे दक्षा आजनो हि नो शुम्भमा आनर्तायुभिर्मृज्यमा आनो गभस्त्योः पवते वारे अव्यये स विश्वा आदाशुषे वसु सोमो दिव्यानि पार्थिव पवतामान्तरिक्ष्या आदिवस्पृष्ठमश्वयुर्गौ ययुः सोमरोहसि वीरयुः शवसस्पते स सुतः पीतये वृषा सोमः पवित्रे अर्षति विघ्नन् रक्षांसि देवजुः स पवित्रे विचक्षणो हरिरर्षति धर्णसिः अभिजोनिङ्कनिक्रदते स वाजीरोचनादिवः पवमानो विधावति रक्षोहावारमव्ययम् सत्रितस्याधिसान विपवमानो अरोचजते
जामिभिः सूर्यम् सह सवृत्रः वृषा आसुतो वरिवो विददाभ्यः सोमो वाचमिवासरते स देवः कविने एषितो ओभिद्रोणानि इन्दुरिन्द्रायमम्हना एष उस्य वृषारथो व्योवारेभिरर्षति गच्छन् वाजम् सहस्रिणम् एतन्त्रितस्य जोषणो हरिम् भिन्वन्त्यद्रिभिः इन्दुमिन्द्रायपीतजे एतन्त्यम् हरितो दशमर्मृज्यन्ते अपस्युवाः याभिर्मदायशुम्भते एषस्य मानुषीष्वास्येनो न भिक्षुसीदति गच्छन् जारो न जोषितम् एषस्य मद्यो रसोपचष्टे दिवः शिशुः य इन्दुर्वारमाविशते एषस्य पीतजे सुतो हरिरर्षति धर्णसिः क्रन्दने योनिमभिप्रियम् आशुरर्ष बृहन्मते परिप्रियेण धाम्ना यत्र देवा इति ब्रवन्ने परिष्कृण्वन्न निष्कृतम् जनायगातयन् दिशाः वृष्टिम् दिवः परिस्रव सुत एति पवित्र आत्पिशिन्दधा न ओजसा विचक्षाणो विरोचयन्ने अयम् सजो दिवस्परिरघुजामा पवित्र सिन्धो ओरूर्माव्यक्षरत् आविवा आसन् परावतो अथो अर्वावतः सुतः इन्द्रायसिच्यते मधु समीचीना अनूषत हरिम् भिन्वन्त्यद्रिभिः यो नावृतस्य सीदत पुनानो अक्रमीदभिविश्वामृधो विचर्षणिः शुम्भन्ति विप्रम् धीतिभिः आयोनिमरुणोरुहद्गमदिन्द्रम् वृषा आसुतः ध्रुवे सदसि सीदति नूनो रगिम् महामिन्दोऽस्मभ्यम् सोमविश्वताः आपवस्व सहस्रिणम् विश्वा सोमपवमानद्युम्नानीन्दवाभर विदाः सहस्रिणीरिषाः स नः पुनान आभररजिम् स्तोत्रे सुवीर्यम् जरितुर्वर्धजागिराः पुनान इन्दवाभरसो मद्विबर्हसम् रगिम् वृषन्निन्दो न उक्थ्यम् प्रजेगावो न भूर्णजस्त्वेषा अजासो अक्रमुः घ्नन्तः कृष्णामपत्वचम् सुवितस्य मनामहेति सेतुम् दुराव्यम् साह्वाम् सोदस्युमव्रतम् शृण्वे वृष्टेरिव स्वनः पवमानस्य शुष्मिणाः चरन्ति विद्युतो दिवि आपवस्व महीमिषङ्गोमदिन्दो हिरण्यवत् अश्वावद्वाजवत्सुतः सपवस्व विचर्षण आमहीरोदसी पृण उषाः सूर्यो न रश्मिभिः परिणः शर्मयन्त्याधारजा सोमविश्वताः सरारसेव विष्टपम् जनयन् रोचनादिवो जनयन् अप्सु सूर्यम् वसा आनोगा अपोहरीः एष प्रत्नेन मन्मना देवो देवेभ्यः परी धारजापवते सुतः
वावृधानाजतुर्वजे पवन्ते वाजसातजे सोमाः सहस्रपाजसः दुहानः प्रत्नमित्पजः पवित्रे परिषिच्यते क्रन्दन् देवान् अजीजनते अभिविश्वानि वार्याभिदेवान् ऋतावृधाः सोमः पुनानो अर्षति गोमन्नः सोमवीरवदश्वावद्वाजवत्सुतः पवस्व बृहतीरिषाः यो अत्य इव मृज्यते गोभिर्मदागहर्यतः तङ्गीर्भिर्वा सजामसि तन्नो विश्वा अवस्युवो गिरः शुम्भन्ति पूर्वथा इन्दुमिन्द्राजपीतये पुनानो जातिहर्यतः सोमो गीर्भिः परिष्कृतः विप्रस्य मेध्यातिथेः पवमानविदारगिमस्मभ्यम् सोमसुश्रियम् इन्दो सहस्रवर्चसम् इन्दुरत्यो न वा आजसृत्कनिक्रन्ति पवित्र यदक्षारति देवजुः पवस्व वाजसातजे विप्रस्य गृणतो वृधे सोमरास्व सुवीर्यम् हरिः ओम्।